एकशृगाल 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 वनं गच्छति एकशृगाल वनं गच्छति पिपासा पिपासा तस्य बुभुक्षा पिपासया बुभुक्षया वनं गच्छति सः वनं गच्छति सः वनं गच्छति तत्र गच्छति किमपि न लभते इतोपि गच्छति किमपि न लभते शान्त जायते घिन्न जायते शान्त जायते घिन्न जायते किञ्च करोति सः किञ्च करोति किञ्च करोति सः किञ्च करोति वामतः पश्यति दक्षिणतः पश्यति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति स्वेन जायते स्वेन जायते तृषा जायते तस्य स्वेदः जायते तृषा जायते किञ्च पश्यति सः किञ्च पश्यति किञ्च पश्यति सः किञ्च पश्यति पश्यति द्राक्षालता सः पश्यति द्राक्षाफलं पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् उपरि उपरि लतासु दृश्यते च तत्फलम् उपरि उपरि लतासु दृश्यते च तत्फलम् अनुक्षणं तन्मुखे रसः जायते अनुक्षणं तन्मुखे रसः जायते किञ्च करोति सः किञ्च करोति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति स्वेदः जायते तस्य शमः जायते स्वेदः जायते तस्य शमः जायते किं कथयति सः किं कथयति आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् इत्येवं कथयति सत्फलायते इत्येवं कथयति सत्फलायते इत्येवं कथयति सत्फलायते इत्येवं कथयति सत्फलायते।